नवगो छेन्दसोतं परकं कामे पनुद ब्राह्मण संखारानं खयं न्यत्वा अकतनुषि ब्राह्मण यदा द्वयेषु धमेषु पारगु होते ब्राह्मणो अथ स सबे संयोगा अत्थं गच्छन्ते जानतो यस पारम अपारं वा पारापारं न व्यजते वीतदरं व्यसंयुतं तमहं ब्रूमि ब्राह्मणं ध्यायें विरजमासीनं कतकिचमनासवम् उत्तमत्थमनुपतं तमहं ब्रूमि ब्राह्मणं देवा तपति आदिचो रतिमा भाति चंदेमा सनद्धो खतेयो तपते ध्यायी तपते ब्राह्मणो अथ सबमहोरतिं बुद्धो तपते तेजसा बाहितपापोते ब्राह्मणो समचर्यया समनोति विचते पभाजयमतनो मलं तस्मा पभजितो ति विचते न ब्राह्मणस पहरेय नास मुञ्चेत ब्राह्मणो धी ब्राह्मणस हन्तारं ततो धी यस मुञ्चते न ब्राह्मणसेतदकिञ्चसेयो यदा निषेधो मनसोपयेः यतो यतो हिंसमनो निवर्तते ततो ततो समतिमेव दुःखम् यस कायेन वाचाय मनसा नत्थे दुकटं संहुतं तिहे ठानेः तमहं ब्रूमि ब्राह्मणं यं हा धमं व्यजानेय समासंबुद्धदेशितं सकचं तं नमसेय अगिहुतं व ब्राह्मणो न जटाहि न गोतेन न जचाहोति ब्राह्मणो यं हि सचञ्च धमो च स्वशुचिषु च ब्राह्मणो किं ते जटाहे दुमेध किं ते अजनसाटेया अभ्यन्तरं ते गहनं बाहिरं परिमजसे पंसुकूलधरं जन्तुं केशं धमनि सन्थतम् एकं वनस्मिं ध्यायन्तं तमहं ब्रूमि ब्राह्मणं न चाहं ब्राह्मणं ब्रूमे योनिजं मतिसंभवं भोवादिनां स्वहोते सचे होति सकिञ्चनो अकिञ्चनम् अनादानं तमहं ब्रूमि ब्राह्मणं सबसंयोजनं छेत्वा युवे न परितसते संगातिगं व्यसंयुतं तमहं ब्रूमि ब्राह्मणं छेत्वा नद्यं वरतञ्च सन्दानं सहनुकमम् उक्कितपलिघं बुद्धं तमहं ब्रूमि ब्राह्मणम् अकोसं बधबन्धञ्च अदुट्ठो योति तिक्खते खन्तिबलं बलानीकं तमहं ब्रूमि ब्राह्मणम् बतवन्तं शीलवन्तं अनुसदं दन्तं अन्तिमशारीरं तमहं ब्रूमि ब्राह्मणं वारि पोक्खरपतेव आर्गेरेव सासपो यो न लिम्पति कामेषु तमहं ब्रूमि ब्राह्मणं यो दुःखसपजानाते यदेव खयमतनो पनभारं व्यसंयुतं तमहं ब्रूमि ब्राह्मणं गम्भीरपयं मेधाव्यं मगामगसकोवेदम् उत्तमत्थमनुपतं तमहं ब्रूमि ब्राह्मणम् असंसट्ठं गहट्ठेः अनागारेः चुभयम् अनोकसारिमपेच्छं तमहं ब्रूमि ब्राह्मणं निधाय दण्डं भूतेषु तसेषु थावरेषु च यो न हन्ति न घातेते तमहं ब्रूमि ब्राह्मणम् अविरुद्धं विरुद्धेषु अतदण्डेषु निभूतं सादानेषु अनादानं तमहं ब्रूमि ब्राह्मणं यस रागो च दोषो च मानो मक्खो च पातितो सासपोरेव आरगा तमहं ब्रूमि ब्राह्मणम् अककसं विज्ञापनें गिरं सचमुदीरये याय नाभिसजे कञ्चय तमहं ब्रूमि ब्राह्मणं योददीघं व रसं वा अणुं तूलं शुभाशुभं लोके अदिनं नादेयते तमहं ब्रूमि ब्राह्मणम् आसा यस न व्यजन्ते अस्मिन् लोके परं हि च निरासासं व्यसंयुतं तमहं ब्रूमि ब्राह्मणं यसालया न व्यजन्ते अन्याय अकथंकथि अमतोगदमनुपतं तमहं ब्रूमि ब्राह्मणं योधपुण्यञ्च पापञ्च उभो संगमुपचगा अशोकं विरजं शुद्धं तमहं ब्रूमि ब्राह्मणं चन्दं व विमलं शुद्धं विपसनमनावलं नन्दीभव परिक्षीणं तमहं ब्रूमि ब्राह्मणं योमं पलेपथं दुगं संसारं मोहमचगा तिनो पारगतो झायि अनिजो अकथंकथि अनुपादाय निभुतो तमहं ब्रूमि ब्राह्मणं योद्कामे पहन्त्वान् अनागारो परिभजे कामभव परिक्षीणं तमहं ब्रूमि ब्राह्मणं योद्धतन्हं पहन्त्वान् अनागारो परिभजे तन्हाभव परिक्षीणं तमहं ब्रूमि ब्राह्मणं हित्वा मानुसकं योगं दिवं योगम् उपचगा सबयोगविसंयुतं तमहं ब्रूमि ब्राह्मणं हित्वा रतिञ्च अरतिञ्च सीतिभूतं निरुपधिं सबलोकाभिभूं वीरं तमहं ब्रूमि ब्राह्मणं च्युतिं यो वेदि सतानम् उपपतिञ्च सबसो असतं सुगतं बुद्धं तमहं ब्रूमि ब्राह्मणं यस गतिं न जानन्ते देवा गन्धर्वमानुषा क्षीणासवम् अर्हन्तं तमहं ब्रूमि ब्राह्मणं यस पुरी च पच्छा च मध्ये च नत्थे किञ्चनम् अकिञ्चनम् अनादानं तमहं ब्रूमि ब्राह्मणम् उसभं पवरं वीरं महिषीं विजितावनम् अनीजं नातकं बुद्धं तमहं ब्रूमि ब्राह्मणम्
पुबेनिवासं यो वेदे सगापायञ्च पसते अथो जातिक्षयं पतो अभिज्ञावोसितो मुने सबवोसितवोसानं तमहं ब्रूमि ब्राह्मणं ब्राह्मणवगो छबीसते मोन्निठितो एतावता सबपठमे यमकवगे चुदस वत्थूने अपमादवगे नव चेतवगे नव पुप्पवगे द्वादश बालवगे पनरस पंडितवगे एकादश अरहंतवगे दस सहसवगे चुदस पापवगे द्वादश दंडवगे एकादश जरावगे नव अतवगे दस लोकवगे एकादश बुद्धवगे नव सुखवगे अट्ठ पेयवगे नव कोधवगे अट्ठ मलवगे द्वादश धमट्ठवगे दस मगवगे द्वादश पकिणकवगे नव नेरयवगे नव नागवगे अट्ठ तन्हावगे द्वादश भिक्षुवगे द्वादश ब्राह्मणवगे चतालिसाते पंचाधिकाने तीने वत्थुसताने सतेविस चतुसता चतुसच विभाविना सततयञ्च वत्थूनं पंचाधिकं समुत्थिताते धमपदे वगानमुदानं यमकपमादो चितं पुप्पं बालेन पंडितो अरहंतो सहसञ्च पापं दण्डेन ते दश जरा अता च लोको च बुद्धो सुखं पेयेन च कोधो मलञ्च धमट्ठो मगवगेन वीसते पकिणं निरयो नागो तन्हा भिक्षु च ब्राह्मणो एते छबीसते वगा देसितादि च बन्धुना गाथानमुदानं यमके वीसते गाथा अपमादं हि द्वादश एकादश चितवगे पुप्पवगं हि सोलस बाले च सोलस गाथा पंडितं हि चतुर्दश अरहन्ते दश गाथा सहसे होन्ति सोलस तेरस पापवगं हि दंडं हि दश सत च एकादश जरावगे अतवगं हि तादश द्वादश लोकवगं हि बुद्धवगं हि ठारस सुखे च पयवगे च गाथायो होन्ते द्वादश चुदस कोधवगं हि मलवगेकवीसते सतरस च धमट्ठे मगवगे सतरस पकिणे सोलस गाथा निरये नागे च चुदस छबीस तन्हावगं हि तेवीस भिक्षुवगिका एकतालिस गाथायो ब्राह्मणे वगमुतमे गाथा सतानि चतारे तेवीस च पुनापरे धमपदे निपातं हि देसितादि च बन्धुनाते धमपदपालि निठ्ठिता भिक्षुवगो चक्षुना संवरो साधु साधु सोतेन संवरो घानेन संवरो साधु साधु जिह्वाय संवरो कायेन संवरो साधु साधु वाचाय संवरो मनसा संवरो साधु साधु सबत्थ संवरो सबत्थ संवुतो भिक्षु सबदुःखापमुच्यते हत्थ संयतो पाद संयतो वाचा संयतो संयतुतमो अज्यतरतो समाहितो एकुसंतुसितो तमाहु भिक्षुं यो मुखसंयतो भिक्षु मंतभाणी अनुद्धतो अत्थं धमञ्च दीपेते मधुरं तसभासितं धमारामो धमरतो धमम् अनुविचिन्तयम् धमम् अनुसरं भिक्षु सद्धमा न परिहायते सलाभं नातिमयेय नानिसंपहयं चरे अनिसंपहयं भिक्षु समाधिं नाधिगच्छते अपलाभोऽपि चे भिक्षु सलाभं नातिमन्यते तं वे देवा प्रशंसन्ते शुद्धाजीविम् अतन्दितं सबसो नामरूपस्मिं यस नत्थे ममायेतम् असता च न शोच्यते स वे भिक्षु ते विचते मेताविहारी यो भिक्षु पसनो बुद्धशासने अधिगच्छे पदं सन्तं संखारूपसमं सुखम् सिंच भिक्षु इमं नावं सिता ते लहमेसते छेत्वा रागञ्च दोषञ्च ततो निबानमिहिसे पंचछेन्दे पंचजहे पंचच्युतरे भावये पंचसंगातिगो भिक्षु औघतिनो ते विचते झाय भिक्षु मा पमादो मा ते कामगुणे रमेषु चितं मा लोहगुलं गिली पमतो मा कंदे दुःखमिद ते डह्यमानो नत्थे जानम अपयस पया नत्थे अजायतो यम हि जानञ्च पया च स वे निबानसन्तिके सुन्यागारं पविट्ठस संतचितस भिक्षुनो अमानुषीरते होते समाधमं विपसतो यतो यतो समसते खन्धानम् उदयभयं लभति पीतिपामोजम् अमतं तं विजानतं तत्रायमादे भवते यद् पयस भिक्षुनो इन्द्रियगुति संतुष्टे पातिमोक्षे च संवरो मिते भजसु कल्याणे शुद्धाजीवे अतन्दिते पटिसंथारवुत्यस आचारकुशलोऽस्यया ततो पामोज बहुलो दुःखसन्तं करिसते वसिकाव्यय पुप्पाने मदवानि पमुञ्चते एवं रागञ्च दोषञ्च विपमुञ्चेत भिक्षवो संतकायो संतवाचो संतवा सुसमाहितो वन्तलोकामिसो भिक्षु उपसन्तो ते विचते
अतना चोदयतानं पटिमंसेथ अतना।